समुद्राधोर्मिर्मधमम् उदारदुभागं सुनाथमपदत्वमानज मृतस्य नामगैतेयरस्ति लिख्वा देवानामृतस्य नाभिः वयं नामक्षप्रभामा घटस्यास्मिन् यज्ञे धारयामानमोभिः उपब्रह्माजुणवन्धस्य वानञ्जलशृङ्गोममे गौर एतत् तत्त्वारिशृङ्गात्रयो अश्वराधाद्वे दीर्घे सप्तहस्तादोऽस्य एतावद्धो वृषभो रोदरीति महो देवो मध्यम् आदाय ये अग्नयः समयसा ओषधेषु वनस्पतिषप्रविष्टाः ते विराजमभिजयन्तदर्भा ओषधन्नाथेः द्विगभेदविस्मये सप्तदे अग्ने बलिः सप्तजिह्वा सप्तर्षयः सप्तधामप्रियाणि सप्तरत्निजः सप्तधात्वा विजन्ति सप्तहोत्राणि दधान विद्वान् सप्तयोगेना प्रणस्वाहेन स्वाहा ॐ श्रीं ह्रीं नमः स्वाहा ॐ नमो नारायणाय स्वाहा ॐ श्रीं हं रुद्रं वीरं महाविष्णुं दलन्तं सर्वतोमुखं सिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् हं ह्रीं ॐ स्वाहा ॐ ह्रीं हं रुद्रं वीरं महाविष्णुं दलन्तं सर्वतोमुखं सिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् हं ह्रीं ॐ स्वाहा भरं मन्त्रं मोदे माघये आये अस्मे च शृम्भरे अग्निर्भोद्धादिवः कथपरिः पृथिव्या अयम् अपागुं रेखागुं भिजिन्वते ॐ च मेदश्च मे यज्ञोपजते नमश्च यज्ञे गुरुं नित्यं तस्मै नमः अग्नये नमः ॐ स्वस्ति श्रद्धां मेधां यः प्रज्ञां विद्यां बुद्धिं श्रियं वरम् आयुष्यं आरोग्यं देहि मे हव्यवाहन देहि मे हव्यवाहन ॐ नम इति नमस्ते गाढवद्याय नमस्ते दक्षिणाग्ने नमः आहवनीयाय महायज्ञे नमो नमः आगद्वयोपवाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्दकेशव केशवासुदेव नमोऽस्तुते आयेन वाचामृतेन्द्रियवाग्ध्यात्मनावाग्रवे स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं भवेत् तत्सर्वं कृपयां देव नारायणोऽस्तुते सर्गमिन्दुमात्राणि पदवादाक्षराणि च न्यूनानि जानिष्टानि क्षमस्व मृगान्तव यत्करोमि यदश्नामि यज्जोमि यदामिकरे यत्तवश्यामि भगवन् तत्करोमि त्वदर्पणम् ब्रह्मार्पणं ब्रह्महविर्ब्रह्माणो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना अन्नहीनं क्रियाहीनं भक्तिहीनं साधना यद्भुतं तदेव परिपूर्णं तदस्तुते प्रायश्चित्तानि च निजानि तपः कर्मात्मकानि वै यानि येषामशेषाणां श्रीकृष्णाय स्मरणं वरम् श्रीकृष्ण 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 विघ्नेश्वराय नमः श्रीयोगलक्ष्मीनायिका समेत श्रीभागवत